ऋणमोचक मङ्गलस्त्रोतम् मङ्गलो भूमिपुत्रस्य ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मविरोधकः लोहितो लोहिताक्षस्य सामागानं कृपाकरः धरात्मजः कुजौ भौमो भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टिः कर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रं वाप्नुयात् धरणी गर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम् स्तोत्रम् अंगारकस्यैतत्पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवत् क्वचित्।